सिद्धान्तबिन्दौ अष्टमश्लोकस्य व्याख्यानं विचार्यमाणं वर्तते। तत्र पञ्चीकरणमधिकृत्य कश्चिद्विचारः प्रवृत्तः। तत्र पञ्चानामेव मेलने अपि अवयुत्यानुवादेन त्रिवृत्करणोपपत्तिः। यद्यपि युक्त्या पञ्चीकरणम् एव शास्त्रसम्मतमिति निश्चीयते, तथापि छान्दोग्यस्य षष्ठाध्याये त्रिवृत्करणं श्रूयते। तासां त्रिव्रतं त्रिव्रतमेकैकम् एकैकां करवाणी इति त्रिवृत्करणं श्रुतं वर्तते। यदि पञ्चीकरणम् एव अस्माकं सम्मतं, तर्हि अस्य श्रुतस्य त्रिवृत्करणस्य का गतिः इति कश्चन पृच्छेत्। तत्रेदमुच्यते, तत्र पञ्चानामेव मेलने अपि यद्यपि पञ्चापि भूतानि मेलनं प्राप्नुवन्ति, तथापि छान्दोग्ये यत् त्रिवृत्करणं श्रुतं तत् अवयुत्यानुवादेन इत्याचार्यैरुच्यते। अवयुत्यानुवादेन इत्युक्ते कस्यचित् समुदायस्य एकदेशस्य एव क्वचिदनुवादः क्रियते। यथा अत्र के सन्ति इति कश्चन पृच्छति चेत् कश्चन सर्वेषामपि नाम जानीयात्, सः एते जनाः सन्ति इति सर्वेषामपि नामानि वदेत्। किन्तु कश्चन अन्यः सर्वेषां नाम न जानाति, एतेषु जनेषु के प्रमुखाः सन्ति तेषामेव नाम वदेत्। अथवा येषां चित्रं पटले दृश्यते तेषामेव नाम ब्रूयात्। केषाञ्चित् चित्रं पटले न दृश्यते तेषां नाम सः न वदेत्। अयमेव अवयुत्यानुवादः इत्युच्यते। नाम समुदायस्य एकदेशस्य अनुवादः इत्यभिप्रायः। तदेव व्याख्याने उक्तं वर्तते, समुदायात् एकदेशस्य पृथगुक्त्या पञ्चीकरणस्य न्यायसिद्धस्य त्रिवृत्करणरूप एकदेशोक्त्या इति यावत्। त्रिवृत्करणस्य एकदेशः न पञ्चीकरणस्य एकदेशः त्रिवृत्करणम् एव छान्दोग्ये श्रुतं वर्तते। तस्य अभिप्रायः त्रिवृत्करणम् एव वर्तते इति न, त्रयाणामेव मेलनं भवति इति तस्य अभिप्रायः न भवति। पञ्चानामपि मेलनं भवत्येव, किन्तु तस्य एकदेशः एव तत्र अनूदितो वर्तते इत्यभिप्रायः। त्रिवृत्करणोपपत्तिः। एवं त्रिवृत्करणश्रुतेः उपपत्तिर्वर्तते। त्रिवृत्करणश्रुतिः उपपन्ना भवति। इदानीं कश्चन पूर्वपक्षी ब्रूयात्, तत्र त्रिवृत्करणमेव श्रुतम् इति कृत्वा
त्रिवृत्करणम् एव अस्ति, पञ्चीकरणं नास्ति इति कश्चन चिन्तयेत्। तदा वयं वदामः, यदि त्रिवृत्करणश्रुतेः अयम् अभिप्रायः स्वीक्रियते तर्हि तत्र वाक्यभेदप्रसङ्गो भवेदिति। वाक्यभेदप्रसङ्गः कथं भवति इति चेत्, त्रिवृतं त्रिवृतं करवाणी इत्यस्ति। त्रिवृतं करवाणी इति श्रुतं वर्तते। तत्र मीमांसायां कश्चन नियमो वर्तते। एकस्य वाक्यस्य एकः एव अर्थः स्यादिति। एकस्य वाक्यस्य अर्थद्वयं कल्पयितुं न शक्यते। यदि एकस्यैव वाक्यस्य अर्थद्वयं कल्प्यते तर्हि तस्य नाम वाक्यभेदः इति। वाक्यभेदः इति कश्चन दोषः। शास्त्रे एकस्य वाक्यस्य अर्थद्वयं न भवितुमर्हति। यदि अर्थद्वयं स्वीक्रियते तर्हि वाक्यभेददोषः आयाति इति मीमांसाशास्त्रे कश्चन नियमो वर्तते। तस्मात् यदि त्रिवृतं करवाणी इत्यस्य एवं अर्थः स्वीक्रियते, कथं? त्रिवृतम् एव इति। त्रिवृतं करवाणी इत्यस्य अर्थः त्रिवृत्करणम् एव अस्ति, न तु पञ्चीकरणम्। त्रिवृत्करणम् एव सम्यक् इति स्वीकृते सति किं भवति? तत्र वाक्यद्वयं वक्तव्यं भवति। त्रिवृत्करणम् अस्ति इति एकं वाक्यम्, अपरं वाक्यं पञ्चीकरणं नास्ति इति। तथा सति एकस्यैव वाक्यस्य अर्थद्वयं कल्पितं भवति इति कृत्वा तत्र वाक्यभेददोषः। तस्मात् त्रिवृत्करणश्रुतेः त्रिवृत्करणम् एव इत्यर्थः स्वीकर्तुं न शक्यते इत्यभिप्रायः। नाम पञ्चीकरणं नास्ति इत्यर्थः स्वीकर्तुं न शक्यते। त्रिवृतम् एव इति मतकल्पनायां वाक्यभेदप्रसङ्गः। त्रिवृतम् एव, त्रिवृतं करवाणी इत्यस्ति, तत्र त्रिवृतम् एव इति कल्पनायां वाक्यभेदप्रसङ्गो भवति। नाम तत्र पञ्चीकरणं नास्ति इत्यपि कल्पितं भवति इति वाक्यभेदप्रसङ्गः। एवं पञ्चीकरणे स्वीकृते सति त्रिवृत्करणश्रुतेः विरोधः परिहृतः। इदानीं त्रिवृत्करणश्रुतेः विरोधो नास्ति इति सिद्धम्। इदानीं सूत्रविरोधो वर्तते वा इति चिन्तनीयम्। श्रुतिविरोधः नास्ति, सूत्रविरोधः वर्तते वा? कथं सूत्रविरोधः शङ्क्यते इति चेत् सूत्रेऽपि त्रिवृत्करणमुपदिष्टं वर्तते। त्रिवृत्कुर्वत उपदेशादिति सूत्रं तु अनुवादकत्वान्न पञ्चीकरणं न्यायसिद्धं बाधितुमुत्सहते। तत्र त्रिवृत्कुर्वत उपदेशादिति सूत्रे उक्तं वर्तते।
अस्य सूत्रस्य पंचीकरणस्य पंचीकरणेन सह विरोधो वर्तते वा इति चेत् विरोधः नास्ति। कुतो विरोधः नास्ति इति चेत् अस्मिन् सूत्रे श्रुतस्य त्रिवृत्करणस्यैव अनुवादः कृतो वर्तते। यत् त्रिवृत्करणं छान्दोग्ये श्रूयते तस्य अनुवादकमेव इदं सूत्रम्। तत्र नूत्नतया किमपि साधितं नास्ति। त्रिवृत्करणम् एव सम्यक्, त्रिवृत्करणमेव सत्यमिति साधितं नास्ति इति कृत्वा अस्य सूत्रस्यापि विरोधो नास्ति। त्रिवृत्कुर्वत उपदेशादिति सूत्रं तु अनुवादकत्वात्। इदं सूत्रं केवलम् अनुवादकं भवति। यत् श्रुतं नाम यत् छान्दोग्ये श्रूयते तस्य अनुवादकमेवेदं सूत्रम्। तस्मात् यदि श्रुतेरेव विरोधो नास्ति तर्हि सूत्रस्यापि विरोधो भवितुं नार्हति। अनुवादकत्वात् न पंचीकरणं न्यायसिद्धं बाधितुम् उत्सहते। इदं सूत्रं न्यायसिद्धं पंचीकरणं बाधितुं न उत्सहते, न क्षमते इत्यभिप्रायः। न उत्सहते इत्युक्ते न क्षमते, न शक्नोति। इदानीं पंचीकरणस्य अन्यदपि किञ्चित् प्रमाणम् उच्यते। मेलनप्रतीतिश्च शरीरादौ पञ्चानाम् अविशिष्टा एव। अस्मिन् शरीरे, अस्माकं शरीरादौ, शरीरे वा क्वचित् बाह्ये पदार्थे वा पञ्चानामपि मेलनप्रतीतिः अविशिष्टा एव। तत्र त्रयाणामेव मेलनं न दृश्यते, पञ्चानामपि भूतानां मेलनं दृश्यते। यथा शरीरे अपि यथा त्रयः भूताः मिलिताः दृश्यन्ते तथैव आकाशः वायुश्च अस्मिन् शरीरे दृश्यते। एतेनापि किम् अवगन्तुं शक्यते इति चेत् पञ्चानामपि मेलनं भवति इत्येतद् अवगन्तुं शक्यते। इत्यपि पंचीकरणमेव न्यायम्, न तु त्रिवृत्करणम् इत्यभिप्रायः। अपि च पंचीकरणे एव आचार्याणामपि सम्मतिर्दृश्यते। पंचीकृतपञ्चमहाभूतानीति च भाष्यकारवचनम्। भाष्यकारस्यापि ईदृशं वचनं दृश्यते। किं पंचीकृतपञ्चमहाभूतानि इति। तस्मात् पंचीकरणम् एव भाष्यकारसम्मतमपि इत्यवगम्यते। तस्मात् अलमनेन अनात्मचिन्तनेन इति दिक्। तस्मात् इत्युक्ते यस्मात् भाष्यकाराणामपि पंचीकरणमेव सम्मतम्। तस्मात् अनेन अनात्मचिन्तनेन इदं पंचीकरणविषये या चर्चा प्रचलति सा अनात्मचिन्तनम्। अनात्मविषये अस्माभिर्वेदान्तिभिरतीव आग्रहो न करणीयः। कुतः? तत्तु मिथ्या एव। मिथ्याविषये अनात्मनि अतीव आग्रहः न करणीयः इति विवक्षित्वा आचार्यो ब्रूते
अलम अनेन अनात्मचिन्तनेन इति दिक् इति दिक् दिक् इत्युक्ते अत्र इयं चर्चा अत्र समाप्यते इत्यभिप्रायः। पञ्चीकरणं वा सम्यक् त्रिवृत्करणं वा इति इयं चर्चा इत्थं समाप्यते। तानि च पञ्चीकृतानि पञ्चमहाभूतानि मूर्ताख्यानि मिलित्वा एकं कार्यम् इन्द्रियाणाम् अधिष्ठानं भोगायतनम् उत्पादयन्ति। तानि च पञ्चीकृतानि पञ्चमहाभूतानि। एतानि पञ्चीकृतानि पञ्चमहाभूतानि मूर्ताख्यानि। पञ्चीकृतानि भूतानि मूर्तानि मूर्तानि भवन्ति नाम स्थूलानि इत्यभिप्रायः। सूक्ष्माणि भूतानि अपञ्चीकृतानि अमूर्तानि इत्युच्यन्ते। तदपेक्षया एतानि स्थूलानि भवन्ति इति कृत्वा मूर्तानि। मिलित्वा एतानि पञ्चीकृतानि भूतानि मिलित्वा एकं कार्यं जनयन्ति उत्पादयन्ति। तत् किं कार्यं? भोगायतनम्। अस्माकं भोगानाम् आयतनम्। इन्द्रियाणाम् अधिष्ठानं। तद्भोगायतनम् इन्द्रियाणाम् अधिष्ठानं भवति। यत्र इन्द्रियाणि तिष्ठन्ति तत् भोगस्य अधिष्ठानं भवति। इन्द्रियाणि भोगसाधनानि भवन्ति। तानि भोगसाधनानि यत्र तिष्ठन्ति, यम् आश्रित्य तिष्ठन्ति, यत् आश्रित्य तिष्ठन्ति तत् भोगायतनं भवति। तदेव शरीरम् इत्युच्यते। तदेव इदं शरीरम्। अत्र शरीरम् इत्युक्ते स्थूलशरीरं विवक्षितम्। तदेव स्थूलशरीरम् इत्युच्यते इत्यभिप्रायः। अत्र अधिष्ठानं भोगानाम् अधिष्ठानं नाम संयोगसम्बन्धेन आश्रयः इति व्याख्यानम्। संयोगसम्बन्धेन भोगानाम् आश्रयो भवति इदं स्थूलशरीरम्। एतेषु शरीरेषु अपि भेदो वर्तते। कानिचन शरीराणि सत्त्वप्रधानानि भवन्ति, कानिचन रजःप्रधानानि भवन्ति, कानिचन तमःप्रधानानि भवन्ति इत्येतदुच्यते। तत्र सत्त्वप्रधानं देवशरीरं। तत्र नाम तेषु शरीरेषु सत्त्वप्रधानं शरीरं देवशरीरम्। रजःप्रधानं मनुष्यशरीरम्। अस्माकं शरीरं रजःप्रधानम्। तमःप्रधानं तिर्यगादिस्थावरान्तं शरीरं। तिर्यगादिस्थावरान्तं शरीरं। तिर्यगादि नाम पश्वादि, पश्वादीनां शरीरं तमःप्रधानं भवति। तस्य च शरीरस्य पाञ्चभौतिकस्यापि चित्ररूपस्य इव क्वचित् न्यूनाधिकभावो भूतानां न विरुध्यते। यद्यपि सर्वेषु शरीरेषु पञ्चापि भूतानि मिलितानि सन्ति, तथापि
केषुचित् शरीरेषु कस्यचित् भूतस्य आधिक्यं भवेत्। क्वचित् शरीरे कस्यचित् भूतस्य आधिक्यं भवेत्। अस्माकं शरीरे पृथिव्याः आधिक्यं वर्तते। तस्मादस्माकं मनुष्याणां शरीरं पार्थिवं शरीरमित्युच्यते। पार्थिवं नाम यद्यपि पञ्चापि भूतानि सन्ति तथापि पृथिवीतत्त्वस्य अस्मिन् शरीरे आधिक्यमस्ति। तथैव देवतानां शरीरेषु तेजः पदार्थस्य आधिक्यं वर्तते इति क्वचिदुच्यते। तस्मात् देवतानां शरीरं तेजः प्रधानं भवति इति। क्वचित् शरीरे कस्यचित् भूतस्य आधिक्यं भवितुमर्हति। तत् कथं भवति इत्यत्र दृष्टान्तमुक्तं। चित्ररूपम् इव इति। चित्ररूपम् इत्युक्ते अनेकैः रूपैः मिलितैः यद्रूपं भवति तत् चित्रं रूपम् इत्युच्यते। यथा रक्तं, पीतं, हरितं, लोहितं। लोहितम् इत्युक्ते रक्तमेव। रक्तं, पीतं, हरितं, कृष्णं, शुक्लम् एतानि सर्वाणि रूपाणि मिलित्वा एकं रूपमुत्पादयन्ति चेत् तत् चित्ररूपम् इत्युच्यते। तत् तैः अनेकैः रूपैः मिलितैरुत्पादितं रूपं चित्ररूपम् इत्युच्यते। चित्ररूपं सर्वत्र एकरूपमेव भवेदिति नियमः नास्ति। यथा भवतां केषाञ्चित् वस्त्रमपि चित्ररूपमस्ति। तत्र अनेकानि रूपाणि सन्ति। किन्तु कस्यचित् वस्त्रस्य रूपे कस्यचिद् वर्णस्य आधिक्यं स्यात्। कस्यचिद् रूपे रक्तस्य आधिक्यं स्यात्, कस्यचित् हरितस्य आधिक्यं स्यात्। तथैव यद्यपि अत्र पञ्चापि भूतानि मिलितानि सन्ति तथापि कस्यचित् भूतस्य आधिक्यं भवितुमर्हति इत्यभिप्रायः। तस्य च शरीरस्य पाञ्चभौतिकस्य अपि, यद्यपि सर्वं शरीरं पाञ्चभौतिकं, मनुष्याणां वा देवतानां वा सर्वेषामपि शरीरं पाञ्चभौतिकमेव भवति, तथापि चित्ररूपस्य इव क्वचित् न्यूनाधिकभावो भूतानां न विरुध्यते। नाम क्वचित् शरीरे कस्यचित् भूतस्य न्यूनता स्यात्, कस्यचित् भूतस्य आधिक्यं स्यात्, एतन्न विरुध्यते। एवं विषया अपि पञ्चीकृतैकैकभूतजन्याश्च जन्याः चतुर्दशभुवनाख्याः ऊर्ध्वमध्याधो भावेन सत्वरजस्तमोंशप्रधानाः। एवं यथा पञ्चभूतानि पञ्चीकृतानि पञ्चमहाभूतानि मिलित्वा शरीरं जनयन्ति, तथैव तानि विषयान् अपि जनयन्ति। भोग्यान् विषयान् अपि जनयन्ति। एवं विषयाः अपि नाम बाह्याः विषयाः पञ्चीकृत एकैकभूतजन्याः, ते विषयाः पञ्चीकृत एकैकभूतजन्याः भवन्ति। नाम पञ्चीकृता या पृथिवी वर्तते
तस्मात् इयं चराचराणाम् आश्रयभूतम् इयं चराचराणाम् आश्रयभूता पृथिवी उत्पन्ना भवति। पृथिवी इति किंचित् भूतं वर्तते, तत् भूतं मिलित्वा इमां पृथिवीम् उत्पादयति। नाम एकेन एव भूतेन प्रमुखतः एकमेव भूतं वर्तते तत्र, तत् एकं भूतं एकं विषयम् उत्पादयति। नाम यत् या पृथिवी अस्माभिर्दृश्यते इयं पृथिवी भूतादुत्पन्नम् इति वक्तुं शक्यते। नाम अस्माभिर्या पृथिवी दृश्यते सा पृथिवी एव भूतस्य मूलं रूपं नास्ति। पृथिव्याः इयं पृथिवी अस्माकम् आश्रयभूता इयं पृथिवी उत्पन्ना इत्यभिप्रायः। तस्य किंचित् रूपान्तरं भवति। तथा इयं पृथिवी उत्पन्ना भवति। तथैव यज्जलम् अस्माभिर्दृश्यते समुद्रादिकं नद्यादिकं तदपि जलादुत्पन्नं। पंचीकृतं यज्जलं वर्तते तदेव नद्यादिरूपेण दृश्यते, नद्यादिरूपेण अस्माकं विषयो भवति। एवम् एकैकस्मात् भूतात् पंचीकृतादेकैकस्मात् भूतात् एकैकः विषयः उत्पद्यते। अपि च एतान्येव भूतानि मिलित्वा चतुर्दश विषयाः अपि भवन्ति। एतानि चतुर्दश भुवनानि ऊर्ध्वमध्य अधोभावेन व्यवस्थितानि सन्ति। चतुर्दश भुवनानि ऊर्ध्व अधोभावेन परस्परम् ऊर्ध्वाधोभावेन व्यवस्थितानि सन्ति। यथा अयं भूर्लोकः, एतस्मादुपरि भुवः, तस्मादुपरि सुवः इति एवं ऊर्ध्वाधोभावेन व्यवस्थितानि भुवनानि सन्ति। एतेषामपि सत्त्वादीनां तारतम्यं वर्तते। नाम केषुचिद् लोकेषु सत्त्वस्य आधिक्यं स्यात्, केषुचिद् लोकेषु रजसः आधिक्यं भवति, क्वचित् तमसः आधिक्यं भवति इत्येवं। नाम ये लोकाः उपरि सन्ति तत्र सत्त्वस्य आधिक्यं भवेत्। यन्मध्ये वर्तते यथा अस्माकं भूर्लोकः, अत्र रजसः आधिक्यं वर्तते। एतस्मादधः ये लोकाः सन्ति तत्र तमसः आधिक्यं भवति। एवं सत्त्वरजस्तमोंश प्रधानाः क्रमेण एतानि भुवनानि सत्त्वाद्यंश प्रधानानि भवन्ति। एतत् सर्वं ब्रह्माण्डाख्यं विराडिति मूर्तमिति च उच्यते। एतत् सर्वं नाम एतानि चतुर्दश भुवनानि मिलित्वा एकीकृत्य ब्रह्माण्डम् इत्युच्यते।
ब्रह्माण्डम् इत्युक्ते एतेषां चतुर्दशानां भुवनानां यः समूहो वर्तते स एव ब्रह्माण्डम् इत्युच्यते। ब्रह्माण्डाख्यं विराड् इति, एतस्य ब्रह्माण्डस्यैव अपरमभिधानं विराट् इति। यथा अस्मिन् ग्रन्थे हिरण्यगर्भः इति समष्टेः सूक्ष्मशरीरस्य अभिधानमुक्तं, तथैव समष्टेः स्थूलस्य अभिधानं विराड् इत्युक्तं वर्तते। प्रायः अन्यत्र विराड् इति समष्टिस्थूलशरीराभिमानिनः चैतन्यस्य नामकृतं वर्तते, किन्तु अत्र उपाधेरेव अभिधानं विराड् इत्युक्तम्। विराड् इति मूर्तम् इति च उच्यते। इदं सर्वं मूर्तं भवति। विराट् मूर्तम्। अयम् औपनिषदः सृष्टिक्रमः। अयम् एतावत्पर्यन्तं यदुक्तं तत् औपनिषदः सृष्टिक्रमः। उपनिषदा प्रतिपादितः सृष्टिक्रमः, सृष्टेरयं क्रमः। आदौ पञ्चानाम् अपञ्चीकृतानां भूतानामुत्पत्तिः, ततः सूक्ष्मशरीराणामुत्पत्तिः, ततः पञ्चीकरणं, पञ्चीकृतभूतानामुत्पत्तिः, ततः परं शरीराणामुत्पत्तिः, चतुर्दशानां भुवनानामुत्पत्तिः। इत्येवम् उपनिषदि प्रतिपादितः सृष्टिक्रमः। इदानीं प्रलयक्रमः विचार्यते। यथा सृष्टेः क्रमो वर्तते तथैव प्रलयस्यापि कश्चन क्रमः स्यात्। अयं क्रमः अपि सूत्रेषु विचारितो वर्तते। प्रलयस्य क्रमः कः? सृष्टेः क्रमः एव प्रलयस्य क्रमः अपि, उत तद्विपरीतः प्रलयस्य क्रमः इति। तत्र निश्चितं वर्तते प्रलयस्य क्रमः सृष्टिक्रमविपरीतः इति। सृष्टेः यः क्रमो वर्तते तद्विपरीतः प्रलयस्य क्रमः। तत्कथमित्युक्ते यथा कश्चन एकस्मात् स्थानात् अन्यत्र एकेन मार्गेण गच्छति। यथा कश्चन अयोध्यायाः किष्किन्धामागन्तुमिच्छति चेत् सः कथम् अयोध्यायाः किष्किन्धामागच्छेत्? अयोध्यायाः चित्रकूटमागच्छेत्, चित्रकूटात् दण्डकारण्यमागच्छेत्, दण्डकारण्यात् किष्किन्धामागच्छेत् इत्ययं क्रमः। यदि पुनः कश्चन किष्किन्धायाः अयोध्यां प्रतिगन्तुमिच्छति तर्हि कीदृशः क्रमः? तद्विपरीतः क्रमः भवति। किष्किन्धायाः प्रथमं सः दण्डकारण्यं गच्छेत्, ततः चित्रकूटं गच्छेत्, ततः परम् अयोध्यां गच्छेत् इत्ययं विपरीतक्रमः प्रतिगमनस्य भवति। तथैव
सृष्टेः यः क्रमः तद्विपरीतः प्रलयक्रमः न्याय्यः। तद्विपरीतो लयक्रमः, लयक्रमः तद्विपरीतः इत्येतत् सूत्रे निश्चितं वर्तते। विपर्ययेण तु क्रमोत उपपद्यते च इति न्यायादिति भावः। एवं सूत्रं वर्तते, ब्रह्मसूत्रम्। विपर्ययेण तु क्रमोत उपपद्यते च इति नाम लयक्रमः सृष्टिक्रमविपरीतः इति। मूर्तं पञ्चीकृतपञ्चमहाभूततत्कार्यात्मकं विराडाख्यं पृथिव्याद्येकैकभूतलयेन अमूर्ते अपञ्चीकृतपञ्चमहाभूतात्मके हिरण्यगर्भाख्ये स्वकारणे लीयते। अयं लयक्रमः इदानीं विव्रियते। आदौ यत् मूर्तं पञ्चीकृतपञ्चमहाभूततत्कार्यात्मकं, मूर्तं किं पञ्चीकृतपञ्चमहाभूततत्कार्यात्मकं नाम पञ्चीकृतानि पञ्चमहाभूतानि तत्कार्याणि च, एतत् सर्वं मिलित्वा मूर्तं भवति। एतदेव विराडित्युक्तं। विराडाख्यं पृथिव्याद्येकैकभूतलयेन, अत्र अस्मिन् मूर्ते पृथिव्यादीनि एकैकानि भूतानि स्वस्य कारणे लीनानि भवन्ति। पृथिव्याद्येकैकभूतलयेन यदा किञ्चित् लीयते तदा कुत्र लीयते? स्वस्य कारणे लीयते। यथा कश्चन तरङ्गः यदा लयं गच्छति तदा कुत्र लयं गच्छति? स्वस्य कारणभूते जले लीनं भवति। तथैव अमूर्ते अपञ्चीकृतपञ्चमहाभूतात्मके हिरण्यगर्भाख्ये स्वकारणे लीयते। मूर्तम् अमूर्ते लीनं भवति। अमूर्ते, अमूर्तं किम्? अपञ्चीकृतपञ्चमहाभूतात्मके हिरण्यगर्भाख्ये स्वकारणे, स्वकारणे नाम मूर्तस्य कारणे, मूर्तस्य कारणम् अमूर्तं भवति, तस्मिन् अमूर्ते मूर्तं लीयते। स एव दैनन्दिनः प्रलयः। अयमेव दैनन्दिनः प्रलयः इत्युच्यते। प्रतिदिनम् अयं प्रलयो भवति। प्रत्यहमित्युक्ते अस्माकं प्रतिदिनम् इत्यर्थः न। हिरण्यगर्भस्य प्रत्यहम् अयं प्रलयो भवति इत्यभिप्रायः। हिरण्यगर्भस्य यत् दिनं वर्तते तस्य अवसाने ईदृशः प्रलयो भवति। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः इति भगवद्गीतायाः 8मे अध्याये स्मर्यते। तदनुसृत्य ब्रह्मणः यः अहः वर्तते, अहः नाम यद्दिनं वर्तते, यत् अहः वर्तते, दिनं वर्तते, तस्य अवसाने नाम यदा ब्रह्मणः रात्रिर्भवति तदा ईदृशः प्रलयो भवति। नाम स्थूलस्य प्रपञ्चस्य सूक्ष्मे लयो भवति।
तावदेव अयं प्रलयः। तस्मिन् काले सूक्ष्मस्य प्रपञ्चस्य कारणे लयो न भवति। सूक्ष्मस्यापि स्वकारणे लयः कदा भवति इति चेत् एकस्य ब्रह्मणः आयुषः समाप्तौ एव तथा भवति। नाम कल्पान्ते एव, सृष्टेः अन्ते एव तादृशः प्रलयो भवति। अमूर्तञ्च अव्याकृते परमेश्वरोपाधौ अमूर्तम् एकः प्रलयः दैनन्दिनः प्रलयः, अपरः प्रलयः प्राकृतः प्रलयः इत्युच्यते। यदा प्राकृतः प्रलयो भवति तदा किं भवति इति चेत् अमूर्तम् अपि स्वकारणे परमेश्वरस्य उपाधौ लीनं भवति। अमूर्तञ्च, अमूर्तं कुत्र लीयते इति चेत् अव्याकृते। अव्याकृतम् आदौ अस्माभिर्दृष्टम् अव्याकृतं नाम किम् इति। अविद्या तद्व्याप्यम्, अविद्या च तद्व्याप्ये व्याप्यानि च मिलित्वा अव्याकृतम् इत्युच्यते इति। अमूर्तञ्च अव्याकृते, इदम् अव्याकृतं परमेश्वरस्य उपाधिः, तस्मात् परमेश्वरोपाधौ अमूर्तं लीयते। अव्याकृतस्य तु अनादित्वेन कारणाभावान्न लयः। इदानीं कश्चन पृच्छेत्, मूर्तम् अमूर्ते लीयते, अमूर्तम् अव्याकृते लीयते, अव्याकृतं कुत्र लीयते? अव्याकृतं कुत्रापि न लीयते। कुतः? अव्याकृतस्य किमपि कारणं नास्ति। अव्याकृतम् अनादि, तस्य किमपि कारणं नास्ति। लयः इत्युक्ते कार्यं कारणे लीयते। कार्यं यदा स्वस्य कारणे लीनं भवति तदेव लयः इत्युच्यते। अव्याकृतस्य तु कारणमेव नास्ति इति कृत्वा तदव्याकृतं कुत्र लीयेत? तत्र लयं न भवति। अव्याकृतस्य तु अनादित्वेन कारण अभावात् न लयः, अव्याकृतस्य लयो न भवति। प्रलयकाले अव्याकृतं तथैव तिष्ठति। स्वकारणे सूक्ष्मरूपेणावस्थानं लयः इति तल्लक्षणात्। लयः अथवा प्रलयः इत्यस्य लक्षणं किम् इति चेत् स्वकारणे सूक्ष्मरूपेण अवस्थानं लयः। स्वस्य कारणे सूक्ष्मरूपेण, सूक्ष्मरूपेण नाम संस्काररूपेण इत्यर्थः। संस्काररूपेण स्वस्य कारणे अवस्थानं लयः इति लयस्य लक्षणं वर्तते। एतस्मात् लक्षणात् किम् अवगम्यते इति चेत्, यदि कस्यचित् लयः अपेक्षते चेत् तस्य कारणम् अपेक्षितं भवति। यस्य कारणं वर्तते तस्यैव लयः भवितुमर्हति। अव्याकृतस्य कारणम् इति किञ्चित् नास्ति इति कृत्वा अव्याकृतस्य लयः न भवति। अयमेव प्राकृतः प्रलयः।
अयं प्रलयः नाम अमूर्तस्य अव्याकृते लयः, अयमेव प्राकृतः प्रलयः इत्युच्यते। प्राकृतः इत्युक्ते प्रकृतौ प्रलयः इत्यभिप्रायः। अव्याकृतं प्रकृतिः इत्युच्यते तस्मिन् यः प्रलयो भवति। प्रकृतौ भवः प्राकृतः, प्रकृतौ भवः प्राकृतः नाम अव्याकृतं प्रकृतौ मायायां सूक्ष्मरूपेण तिष्ठति। तादृशः प्रलयः प्राकृतः प्रलयः इत्यभिधीयते। एवं द्विप्रकारः प्रलयो वर्तते। एकः दैनन्दिनः प्रलयः, दैनन्दिनः लयः, अपरः प्राकृतः प्रलयः। तत्र दैनन्दिनः प्रलयः हिरण्यगर्भस्य ब्रह्मणः एकस्य दिनस्य समाप्तौ भवति। प्राकृतः प्रलयः एकस्य ब्रह्मणः एकस्य हिरण्यगर्भस्य आयुषः समाप्तौ भवति। इदानीं तृतीयः प्रलयः उच्यते। तृतीयः प्रलयः ब्रह्मज्ञानेन भवति। ब्रह्मज्ञानात् आत्यन्तिकः उच्छेदस्तु आत्यन्तिकः प्रलयः। तृतीयः प्रलयः आत्यन्तिकः प्रलयः इत्युच्यते। आत्यन्तिकः प्रलयः कदा भवति? ब्रह्मज्ञानात्। ब्रह्मज्ञानात् आत्यन्तिकः उच्छेदः, प्रपञ्चस्य आत्यन्तिकः उच्छेदो भवति। ततः परं प्रपञ्चः नास्ति। ज्ञानिनः कृते ततः परं प्रपञ्चः नास्ति। तादृशः प्रलयः आत्यन्तिकः प्रलयः। अत्र अन्ययोः द्वयोः प्रलययोः अपेक्ष्य आत्यन्तिकस्य प्रलयस्य किञ्चित् वैलक्षण्यं वर्तते। अन्ययोः प्रलययोः सृष्टेः विपरीतः क्रमो भवति। दैनन्दिनप्रलयस्य प्राकृतस्य प्रलयस्य च क्रमः सृष्टिक्रमापेक्षया विपरीतो भवति। किन्तु आत्यन्तिकप्रलयस्य तथा नास्ति। सृष्टिक्रमः एव लयक्रमस्तत्र। इत्युक्ते तत्र कारणनाशेन कार्यनाशो भवति। कारणनाशपुरस्सरः कार्यनाशो भवति। तत्र नाम ब्रह्मज्ञानेन आदौ अविद्या अपगच्छति। अविद्यायाम् अपगतायां तत्कार्याणि अपि क्रमेण अपगच्छन्ति इति। सृष्टिक्रमः एव तत्र लयक्रमः, न तु तद्विपरीतः इति विशेषः। तदेव व्याख्याने किञ्चिदुक्तम्। आदौ मूलाविद्यारूपकारणोच्छेदः, पश्चात् तत्कल्पितकार्यस्य इत्यर्थः। आत्यन्तिकलये आदौ मूलाविद्यारूपकारणोच्छेदः, आदौ कारणनाशः, ततः परं कार्यस्य नाशः। पश्चात् तत्कल्पितकार्यस्य नाम अविद्याकल्पितकार्यस्य नाशः तत्पश्चात् भवति।
इति अत्र सृष्टिक्रमः एव लयक्रमः न तु विपरीतः। कारणोच्छेदादेव कार्योच्छेदात्। अत्र हेतुः, अत्र सृष्टिक्रमः एव लयक्रमः इत्यत्र कः हेतुः? तत्र कारणोच्छेदादेव कार्योच्छेदो भवति। अन्यत्र तथा नास्ति। अन्यत्र कार्यस्य लयः कारणलयं नापेक्षते अन्ययोः प्रलययोः। तत्र कारणं तथैव तिष्ठति, कार्यं स्थिते कारणे कार्यं लीयते। तादृशौ तौ लयौ, किन्तु अयं तस्माद् विशिष्टः। सर्वं च सृष्टिप्रलयादिकं स्वप्नसृष्टिप्रलयवत् अपारमार्थिकम् अपि वासनादार्ढ्यात् व्यवहारक्षमम् इति न मायिकत्वेऽपि तुच्छत्वप्रसङ्गः। इदानीं कस्यचित् इयं शङ्का स्यात्, या सृष्टिः प्रलयश्च वेदान्तेषु विचार्येते, तस्य मायिकत्वं सिद्धान्तिनाभ्युपेयते इति चेत् सृष्टेः प्रलयस्य च तुच्छत्वं स्यात्, शून्यत्वं स्यात्। तस्मात् तस्याः चर्चायाः किं प्रयोजनम् इति कश्चन पृच्छेत्। तदा सिद्धान्ती ब्रूते, यद्यपि इदं मायिकं भवति, सृष्टिः लयश्च उभे अपि मायिके एव, मायाकार्यमेव, मायया एव सृष्टिः प्रतीयते, मायया एव लयोऽपि। वस्तुतः सृष्टिर्वा लयोऽपि नास्ति। तथापि तस्य तुच्छत्वं नास्ति। कुतस्तुच्छत्वं नास्ति इत्येतदुच्यते। सर्वं च सृष्टिलयादिकं, सृष्टिः प्रलयः स्थितिः अपि, आदिकम् इत्यनेन स्थितिः अपि। यदि सृष्टिः मायिका, लयः अपि मायिकः, तर्हि स्थितिरपि मायिका एव भवितुमर्हति। स्वप्नसृष्टिप्रलयवत्, यथा स्वप्नसृष्टिः स्वप्नप्रलयश्च मिथ्या, तथैव इयमपि सृष्टिः अपारमार्थिकी एव भवति। अपारमार्थिकम् अपि, सृष्टिप्रलयादिकं स्वप्नसृष्ट्यादिवत् अपारमार्थिकं नाम मिथ्या, सत्यं नास्ति। तथापि अज्ञानिनां तत्र वासनायाः दार्ढ्यं वर्तते। वासनादार्ढ्यम् इत्युक्ते अस्माकम् अत्र दृढा सत्यत्वबुद्धिर्वर्तते। सत्यत्ववासनादार्ढ्यात् सृष्टिः सत्या इति अस्माकं वासना वर्तते। दृढा तादृशी वासना वर्तते, तस्मात् इदमस्माकं व्यवहारक्षमं भवति।
वासनादार्ढ्यात् व्यवहारक्षमम् अयं प्रपञ्चः तस्य सृष्ट्यादिकञ्च अस्माकं व्यवहारस्य विषयो भवति इति। तस्मात् अस्य तुच्छत्वं न शङ्कनीयम्। मायिकत्वे अपि न तुच्छत्वप्रसङ्गः। इदं तुच्छं न भवति। नाम यावत् ब्रह्मज्ञानम् इदं सत्यतया भाति इति कृत्वा ब्रह्मज्ञानात् पूर्वं सृष्ट्यादीनां चिन्ता निष्फला न भवति इत्यभिप्रायः। ब्रह्मज्ञानात् पूर्वं परमार्थस्य ब्रह्मणः प्रतिपादनार्थं सृष्ट्यादीनां चिन्ता अपेक्षिता भवति। तस्मात् सृष्ट्यादीनां चिन्ता न निरर्थिका इत्यभिप्रायः। यथा च एतत् तथा व्यक्तमाकरे। यथा च एतत् नाम यत् अत्र उक्तं सृष्ट्यादीनां तुच्छत्वं नास्ति इत्येतत् तत् आकरे व्यक्तम्। आकरे नाम भाष्यादिषु भाष्यादौ आकरग्रन्थे वेदान्तस्य यः आकरग्रन्थो वर्तते भाष्यादयः ग्रन्थाः सूत्रं ब्रह्मसूत्राणि भाष्याणि एतत् सर्वम् आकरग्रन्थाः इत्युच्यन्ते। आकरे व्यक्तम् इदं स्पष्टम् उक्तं वर्तते। सृष्टिः तुच्छा न भवति। सृष्टेः तुच्छत्वं नास्ति। यद्यपि पारमार्थिकत्वं नास्ति तथापि तुच्छत्वं नास्ति इत्येतत् आकरग्रन्थे स्फुटमुक्तं वर्तते। अत्र स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।